नमस्कारः सुप्रभातं मित्राणि। तो अद्य वयं संस्कृतभाषामनोविज्ञानस्य केचन महत्त्वपूर्णप्रश्नाः सन्ति, तान् प्रश्नानेव आलोचनां कुर्मः एव। गतदिने वयं यदा व्याकरणसम्पर्के चर्चां कुर्वन् आसं, तस्मिन् समये किम् अभवत् इत्युक्ते तत्र नेट्वर्क् समस्या कारणात् तद् सत्रं मध्ये एव स्थगनं जातम्। अतः अद्य चिन्तितवान् अद्य लैव् न कुर्मः, केवलं सामान्यरूपेण प्रश्नोत्तराणामेव चर्चां कुर्मः एव। सम्प्रति संस्कृतभाषाविज्ञानसम्पर्के सामान्यरूपेण चर्चां प्रारम्भं कुर्मः एव। तर्हि पश्यन्तु अत्र मुख्यरूपेण ये केऽपि महत्त्वपूर्णप्रश्नाः सन्ति तान् एव अत्र चर्चां कुर्मः। भाषाविज्ञानस्य प्रारम्भसत्रात् एव आरम्भं कुर्मः एव। ये नूतनाः सन्ति तेषां कृते तु अहं पुनरेकवारं वदामि, भवन्तः यदि वीडियो प्रतिदिनं तु वयं वीडियो प्रेषयामः, तस्य सूचनां यदि भवन्तः न प्राप्नुवन्ति तर्हि सब्स्क्रैब् कुर्वन्तु। तेन सहितं यदि भवन्तः नियुक्तिसम्पर्के सूचनां प्राप्तुम् इच्छन्ति तर्हि भवन्तः इन्स्टाग्राम् मध्ये फलो कुर्वन्तु। पुनश्च PDF आदिकं प्राप्तुं भवन्तः टेलिग्राम् मध्ये प्रविशन्तु एव। पश्यन्तु प्रथमप्रश्नः किम् अस्ति, वैदिकभाषा अत्र ये केऽपि प्रश्नाः सन्ति ते प्रश्नाः प्रमुखरूपेण किं सन्ति इत्युक्ते अस्माकं पूर्वपरीक्षासु अर्थात् भिन्नभिन्नराज्यस्तरीयपरीक्षासु ये प्रश्नाः यत्र यत्र आसन् तान् प्रश्नानेव अत्र सम्प्रति चर्चां कुर्मः। यथा UP टेट् भवतु अथवा DSSB भवतु, उत्तराखण्ड टेट् भवतु, तत्र ये भाषामनोविज्ञानसन्दर्भे प्रश्नाः सन्ति तान् प्रश्नान् चर्चां कुर्मः एव। वैदिक भाषा किस भाषा के सबसे निकट है? अत्र प्रश्नं करोति, अयं प्रश्नः अपि भवन्तः द्रष्टुं शक्नुवन्ति। UGC कोड् भवति 25 मध्ये 1994 पुनश्च 2001 मध्ये अयं प्रश्नः आसीत् एव। अतः पूर्वतनप्रश्नः भाषामनोविज्ञानसन्दर्भात् एव सङ्ग्रहं कृत्वा एव वयं पठामः एव। वैदिक भाषा किस भाषा के सबसे निकट है? हिटाइट, अवेस्ता, पुनश्च भारोपीय भाषा परिवार, अनन्तरम् अस्ति पर्सियन्। अत्र सम्यक् विकल्पः किं भवितुमर्हति भवन्तः वक्तुं शक्नुवन्ति एव। वैदिक भाषा किस भाषा के सबसे निकट है? हिटाइट, भारोपीय भाषा परिवार, अवेस्ता अथवा पर्सियन्। अत्र सर्वे स्मरणे स्थाप्य तत्र सम्यक् विकल्पः भवति अवेस्ता इति। अत्र समुचितविकल्पः किं भवति? अवेस्ता इति एव अत्र सम्यक् विकल्पः भवति एव। अग्रे पुनश्च पश्यामः, क्षम्यताम्। परवर्ती प्रश्नः अस्ति, पश्यन्तु द्वितीयप्रश्नः भवति। प्रश्न भवति भाषा की परिभाषा में अंतर्भूत नहीं है। समान प्रश्न UGC मध्ये अपि आसीत्। UGC नेट परीक्षायां 25 कोड मध्ये D सेट मध्ये आसीत् एव 2003 तमे वर्षे एव। भाषा की परिभाषा में अंतर्भूत नहीं है व्यक्ति, वाणी, यादृच्छिक ध्वनि प्रक्रिया की व्यवस्था, विभाषा अथवा सांकेतिक भाषा। वदामः अत्रापि सम्यक् विकल्पः किं भवति? भाषा की परिभाषा में अंतर्भुक्त नहीं है। अत्र पश्यामः चेत् सम्यक् विकल्पः किं भवति? विभाषा इति। यतोहि व्यक्ति, वाणी, भाषा की एका परिभाषा भवति। यादृच्छिक ध्वनि प्रतीकों की व्यवस्था, यथा किं वक्तुं शक्नुमः, बालानां यद् क्रन्दनं भवति सा अपि एका भाषा भवति। बालाः क्रन्दित्वापि स्वकीयं समस्यामपि प्रदर्शयन्ति एव, अतः सा अपि एका भाषा भवति। व्यक्तवाणी इत्युक्ते यद् वयं मुखेन वदामः, यत् प्रकटनं कुर्मः तदेव भवति व्यक्तवाणी इति। अनन्तरं यादृच्छिक ध्वनि प्रतीकों की व्यवस्था, अर्थात् केषुचित् स्थानेषु एवमपि भवति, यथा एषा अपि एका भाषा भवति। यथा विद्यालयस्य घण्टानादः भवति, तद् किमस्ति? वास्तविकरूपेण ध्वनिः अस्ति एव, ध्वनिप्रतीक् भवति। तेन किं ज्ञायते एव? समय अभवत् इति। अग्रे अस्ति साङ्केतिक भाषा। एषा अपि एका भाषायाः अंशः भवति। यथा मार्गे गमनसमये हॉर्न्स् भवति, तस्मिन् समये हॉर्न्स् चिह्नमेव केवलं भवति। मार्गे गमनसमये ट्राफिक् भवति, तत्र ग्रीन् सिग्नल् भवति, तत् सर्वं किं भवति? साङ्केतिकभाषा भवति। अतः ज्ञातवन्तः विकल्पत्रयं किं भवति? व्यक्तवाणी इत्युक्ते यद् वदामः तद् भवति व्यक्तवाणी। एषा तु भवति भाषायाः परिभाषायाः अन्तर्भुक्ता भवति। यादृच्छिक ध्वनिप्रतीक् यथा घण्टानाद इत्यादि विषये मया उक्तमेव। साङ्केतिकभाषा यथा ट्राफिक् सिग्नल् भवतु, हॉर्न्स् इत्यादि भवति साङ्केतिकभाषा एव। अतः विभाषा इति एव भाषायाः परिभाषायाः अन्तर्भुक्ता नास्ति एव। परवर्ती प्रश्नः अस्ति, भारतीय भाषाओं की जननी, भारतीय भाषाणां जननी एतेषु का अस्ति इति। अत्यन्त सरलः प्रश्नः। UP टेट् 2014 मध्ये आसीत्। द्वितीयं तु OSSTT परीक्षासु अपि अयं प्रश्नः बहुवारम् आसीत् एव। भारतीय भाषाणां जननी का अस्ति? हिंदी, संस्कृत, द्राविड उत वा पञ्जाबी। एवं प्रकारेण चत्वारः विकल्पाः सन्ति एव। वदामः अत्र सम्यक् विकल्पः किं भवति? सम्यक् एव, बहूनाम् उत्तरं तु ऑप्शन B इति अस्ति। संस्कृतमेव भवति अस्माकं किं
भारतीयभाषाणां जननी इति। अग्रे अपि किञ्चित् सामान्यरूपेण पश्यन्तु, भारतीयभाषाणां विभागीकरणं कथं भवति। मुख्यतः भाषावर्ग द्वयोः भवति एव, इत्युक्ते भारतीयभाषावर्गस्य भागद्वयं भवति। एकं भवति आर्यभाषा, अपरम् एकं भवति द्राविडभाषा। पुनश्च द्राविडभाषा अपि द्राविडभाषया अपि भागचतुष्टयं भवति। यथा द्राविडभाषामध्ये तेलुगु आगच्छति, तमिळ् आगच्छति, कन्नड आगच्छति, मालयालम् आगच्छति, अतः एताः भवन्ति द्राविडभाषया अन्तर्भुक्ता। किन्तु आर्यभाषामध्ये के आगच्छन्ति? उत्तरीय, पूर्वीय, पश्चिम। द्राविडभाषायाः व्यवहारः भवति दक्षिणभारते, अतः तत् द्राविडप्रदेशम् इति वदति। आर्यभाषा किं भवति? उत्तरीय, यथा उत्तरभारतेषु भवन्तः द्रष्टुं शक्नुवन्ति हिन्दीभाषया प्रयोगः अधिकः भवति। तथैव उत्तरभारतेषु भवन्तः, उत्तरभारते इत्युक्ते भवन्तः तत्र पश्यन्तु, उत्तरप्रदेशं पश्यन्तु, देहल्लीं पश्यन्तु, हिमाचलप्रदेशं, तत्र तु हिन्दीभाषा प्रभावः अधिकः भवति। मध्यभारते अपि पुनश्च पूर्वभारते, यथा भवन्तः पूर्वभारतेषु भवन्तः आसां, वङ्गाल्, ओडिशा इत्यादि प्रदेशेषु वङ्गाल्, ओडिया, अहमिया इत्यादि भाषा प्रयोगः भवति। परवर्ती समये पश्चिमीयभारते गुजराटी, मराठी एतासां भाषाणां प्रयोगः भवति। अतः भारतीयभाषाणां वर्गीकरणं यदा भवति तदा भारतीयभाषाणां वर्गद्वयं भवति। एकं भवति आर्यभाषा, अपरम् एकं भवति द्राविडभाषा। आर्यभाषा अपि 3 भागेषु विभक्ता, द्राविडभाषा 4 भागेषु विभक्ता एव। परवर्ती प्रश्नः पश्यामः। भाषायाः कौशलानि सन्ति। एतद् राजस्थान पब्लिक सर्विस कमिशनर् मध्ये ग्रेड 2 मध्ये TGT मध्ये आसीत् 2010 तमवर्षे एव। प्रश्नसमानः अपि अस्माकं किं तद् उच्यते, अस्माकम् OSSTT परीक्षायामपि आसीत् एव। भाषायाः कौशलानि सन्ति। कति कौशलानि सन्ति? 3, 4, 10, 14 एवं 4 विकल्पाः सन्ति। भाषायाः कति कौशलानि सन्ति इत्युक्ते अत्र सम्यक् विकल्पः भवति। भाषायाः 4 कौशलानि सन्ति। यथा क्रमानुसारं गच्छामः: श्रवणं, भाषणं, पठनं, लेखनं। 4 कौशलानां विषये अस्माकं तु विस्तृतरूपेण चर्चा पूर्वमेव भीता अस्ति, अतः पुनरेकवारम् अहं तस्मिन् विषये चर्चां नैव करोमि। परवर्ती अस्ति भाषाविनिमयस्य साधनम् अस्ति। भाषाविनिमयनिमित्तम् एतेषु किं साधनं भवति? UGC नेट् 25 मध्ये एव, कोड् मध्ये एव आसीत् 2004 मध्ये एव। भाषा डेस् विनिमयस्य साधनमस्ति। भाषा विचारस्य, आचारस्य, वित्तस्य, वस्तुनः। वित्त इत्युक्ते धनप्रदानस्य एकं माध्यमभाषा न भवति। आचार्य इत्युक्ते अस्माकं व्यवहारप्रदानस्य अपि एकं माध्यमं न भवति। वस्तु अपि आदानविनिमयस्य अपि एकं साधनं न भवति। सम्यक् विकल्पः भवति विचारस्य। अस्माकं मनसि यद् विचारः अस्ति तस्य विचारस्य एव आदानप्रदाननिमित्तमेव भाषा आवश्यकी भवति एव। भवन्तः अपि अत्र उत्तराणि अपि कमेण्ट् बाक्स् मध्ये लिखन्तु एव। कमेण्ट् बाक्स् मध्ये लिखन्ति चेत् तेन किं भवति, ज्ञायते एव कति जनाः सम्यक् रूपेण पश्यन्ति, कति जनाः न पश्यन्ति इत्यादि इत्यादि विषये। परवर्ती अस्ति प्रश्नः बाह्यप्रयत्नस्तु। अत्र पुनरेकवारं भवन्तः द्रष्टुमर्हन्ति, संस्कृतव्याकरणसम्पर्के किञ्चित् प्रश्नः आगच्छति। भाषाविज्ञानसम्पर्के अस्ति, तथापि किम् अस्ति, एतद् प्रयत्नसन्दर्भे एव आगतमेव। पश्यन्तु, बाह्यप्रयत्नस्तु। बाह्यप्रयत्नः कतिविधः इति प्रश्नं करोति। 5, 11, 10, 13। वदामः अत्र सम्यक् विकल्पः किं भवति, बाह्यप्रयत्नः कति भवन्ति। ततः पूर्वं किञ्चित् अहमत्र इतोपि योजयामि। मुख्यतः प्रयत्नः द्विविधं भवति। एकं भवति आभ्यन्तरप्रयत्नः, पुनश्च भवति बाह्यप्रयत्नः इति। अतः सामान्यरूपेण तु ज्ञातव्यम्, आवश्यकं ज्ञानं तु आवश्यकं भवति एव। आभ्यन्तरप्रयत्नः किम् अस्ति, पुनश्च बाह्यप्रयत्नः किं भवति इत्यादि इत्यादि विषये ज्ञानं तु अत्यन्तम् आवश्यकं भवति एव। अयं भागः अपि अत्यन्तं महत्त्वपूर्णं भवति। अहं प्रायः सर्वासु परीक्षासु पश्यामि, तत्र प्रयत्नसन्दर्भात् प्रश्नाः तु आगच्छन्ति। प्रयत्नः पुनश्च उच्चारणम् इति। प्रयत्नं तु मुख्यतः द्विविधं भवति। एकं भवति आभ्यन्तरप्रयत्नः, पुनश्च बाह्यप्रयत्नः इति। आभ्यन्तरप्रयत्ने किं भवति, आभ्यन्तरप्रयत्ने 5 भागेषु विभक्ताः भवन्ति। यथा स्पष्टः, ईषत्स्पष्टः, विवृतः, ईषद्विवृतः, संवृतः। एवं प्रकारेण आभ्यन्तरप्रयत्नः 5 भागेषु विभक्ताः भवन्ति। एतत् स्मरणे स्थापयन्तु। आभ्यन्तरप्रयत्नः 5 भागेषु विभक्तः। परवर्ती समये आगच्छति बाह्यप्रयत्नः इति। बाह्यप्रयत्नः मुख्यरूपेण किं भवति, केषुचित् स्थानेषु अपि एतत् किं भवति, बाह्यप्रयत्नः 8 भागेषु विभक्तः अपि उल्लेखः भवति एव। नैकेषु स्थानेषु 11 भागाः अपि उल्लिखितः भवति। अतः उभयं शुद्धम् इति भवन्तः ग्रहीतुं शक्नुवन्ति। किं भवति बाह्यप्रयत्नविषये, बाह्यप्रयत्नः तु 8 भागेषु ये विभक्ताः सन्ति, तेषां विषये वदामि। यथा प्रारम्भिकसमये आगच्छति विबारः, संवारः, श्वासः, नादः, अघोषः, घोषः, अल्पप्राणः, महाप्राणः। एवं प्रकारेण बाह्यप्रयत्नः 8 भागेषु विभक्तः इति किञ्चित् सामान्यरूपेण स्पष्टायते एव। तद् परवर्ती प्रश्नं पश्यन्तु। अयं प्रश्नः आसीत् UP PGT 2009 मध्ये एव। अहमपि एतद् किं स्थापितवान् आसम्।
हा, पश्यन्तु अत्र किं स्पष्टायते एतद् भवन्तः वर्णालीपुस्तकं यद् अस्ति तत्रापि भाषायाः महत्त्वम् इति प्रथमपुटे एव अपि एतत् अयं विषयः अयं भागः अपि तत्र वर्तते एव। किं वदति अत्र विचार जब ध्वन्यात्मक होकर होठों पर प्रकट होती है तो वो भाषा कहलाती है। ये किसकी विचार है अत्र वदति एव यदा अस्माकं विचारः ध्वनिरूपेण ओष्ठं प्रति आगत्य एव तत् प्रकटनं भवति तदेव भाषा इति केन उक्तम् इति अत्र प्रश्नं करोति एव। डॉक्टर मंगलदेव शास्त्री, डॉक्टर भोलाशंकर व्यास, पतञ्जलि अथवा प्लेटो किम् अत्र सम्यक् रूपेण भवितुम् अर्हति तद् भवन्तः अपि वक्तुं शक्नुवन्ति। अयम् उक्तिः कस्य अस्ति इति यदस्माकं विचारं यदा किम् ओष्ठं प्रति समागत्य प्रकटनं भवति तद् किम् उच्यते इति तद् भाषा उच्यते इति केन उक्तम् इत्युक्ते अत्र सम्यक् विकल्पः भवति। एतद् उक्तिः भवति प्लाटो क्षम्यतां प्लेटो महोदयस्य एव। अत्र किं वदति तत्र वास्तविकसम्पूर्ण तस्य प्लाटो महोदयस्य एव किं तत्र उक्तमस्ति चिन्तनं भाषया सामान्यपार्थक्यः भवति। चिन्तनं यद् किम् अस्ति आत्मनः निरववार्तालापः भवति किन्तु समानरूपेण यदा चिन्तनं मुखे आगयति तदा एव सैव भाषा इति एव भवति एव। अतः उक्ति एतस्य उक्तेः एव कथनकारः कः अथवा उक्तिकारः कः इत्युक्ते प्लाटो एव। परवर्ती प्रश्न अस्ति भाषा संदर्भ में असत्य कथन कौन सा है? अशुद्धम अस्ति एतेषु किम यूपीटीजीटी मध्ये आसीत् प्रश्न एव। भाषा सामाजिकी संपत्ति है, भाषा परिवर्तनशील है, भाषा अनुकरण सादृश्य है, भाषा पैतृक संपत्ति है। अंतिम विकल्प एव शुद्धं भवति। यथा भवन्तः द्रष्टुं शक्नुवन्ति भाषा पैतृक संपत्ति है एतदेव किं भवति नाम अत्र अशुद्धं भवति। अन्यथा भाषा सामाजिकसम्पत्तिः, भाषा समाजात् प्राप्नुमः एवं भाषायाः विकासनिमित्तं भिन्नभिन्नसमाजाः अपि किं तत् प्रयत्नं कुर्वन्ति। यथा संस्कृतभाषायाः विकासनिमित्तं संस्कृतभारती इति संस्था करोति, पुनश्च ओडियाभाषा सुरक्षितं ओडिशावासिनः कुर्वन्ति। यथा सामाजिकसम्पत्तिः अस्ति एव। भाषा परिवर्तनशीला यदि भवन्तः पश्यन्ति चेत् प्रति 10 किलोमीटर् अनन्तरं भवन्तः पश्यन्तु समानभाषा परिवर्तनशीला भवति। एषा उक्तिः अपि सत्यमस्ति एव। भाषा अनुकरणसादृश्यम् अस्ति। भाषां वयम् अनुकरणं कृत्वा एव पठितवन्तः। यथा अहं संस्कृतेन वदामि तस्य कारणं किम् अस्ति अहम् अनुकरणं कृतवान्। ये ज्येष्ठाः संस्कृतेन वदन्तः आसन् तेषाम् अनुकरणं कृत्वा अहं संस्कृतेन कथनम् आरब्धवान् एव। किन्तु मम पैतृके न कोऽपि संस्कृतम् अधीतवान्। एतत् पैतृकसम्पत्तिः एव नास्ति एव। अस्माकं परिवारे एकः अपि न तादृशः अस्ति यः ब्रह्मणि कर्म करोति अथवा तद् संस्कृतभाषाम् अधीतवान्। किन्तु अहम् एव अध्ययनं करोमि। अतः अत्र सम्यक् विकल्पः किम् अस्ति चतुर्थविकल्पः एव भाषा पैतृकसम्पत्तिः। परवर्ती अस्ति प्रश्नः भाषा की वैशिष्ट्य कौन नहीं है? संप्रेषण का साधन, अविच्छिन्न प्रभाव होना, सर्वव्यापक होना, परिवर्तनहीनता। भाषा की वैशिष्ट्य मध्ये अंतर्भुक्त नास्ति। भाषा वैशिष्ट्य कौन नहीं है? अत्र BHU मेट मध्ये तत् प्रश्नः आसीत् एव 2012 मध्ये। वदामः अत्र सम्यक् विकल्पः किं भवति? भाषा का वैशिष्ट्य कौन नहीं है? भाषा संप्रेषणस्य साधनं भवति। एतत् उक्ति शुद्धम् अस्ति एव। भाषा सर्वव्यापक भवति एतदपि शुद्धं भवति। अविच्छिन्न प्रभावः भवति। भाषा अपि एका भवति किम् अविच्छिन्न प्रभाव अविच्छिन्नरूपेण अपि भाषा अपि कार्यं करोति। किन्तु परिवर्तनहीनता एतदेव किम् अस्ति सम्यक् विकल्पः भवति एव। अतः सम्यक् विकल्पः किम् अस्ति ऑप्शन डी एव अत्र अस्माकं सम्यक् विकल्पः भवति एव। परवर्ती प्रश्न अस्ति भाषा की कौन सी प्रकृति सत्य नहीं है? भाषा प्रतीकों की एक व्यवस्था है। जिन प्रतीकों से भाषा का निर्माण होता है उन्हें वाक् प्रतीक कहते हैं। अतः प्रत्येक समुदाय में भाषा एक होती है। भाषा संबंधी प्रतीक यादृच्छिक होती है। पश्यामेव भाषा की कौन सी प्रकृति सत्य नहीं है? एतत् सर्वं भाषायाः प्रकृतयः सन्ति। तेषु एव का प्रकृति सत्यं नास्ति इति वदति। भाषा प्रतीकों की एक व्यवस्था है। यद् चिह्नानि सन्ति तेषाम् एका व्यवस्था अस्ति। सत्यम् अस्ति एव। प्रतीकों का एक व्यवस्था भवति एव। जिन प्रतीकों से भाषा का निर्माण होता है उन्हें वाक् प्रतीक कहते हैं। इत्युक्ते यानि यानि प्रतीकानि नीत्वा वयं भाषायाः निर्माणं कुर्मः तद् वाक् प्रतीक इति उच्यते। तदपि सत्यमस्ति। प्रत्येक समुदाय में भाषा एक होती है। प्रत्येक समुदाय इत्युक्ते प्रत्येक सङ्घटनं यदि वयं पश्यामः तेषां भाषा समाना अस्ति वा? नास्ति एव। पूर्वकाले अपि पश्यन्तु भवन्तः ये राजानः अथवा नृपाः आसन् पुनश्च तेषाम् एकः समुदायः ब्राह्मणानाम् एकः समुदायः तेषां भाषा संस्कृतमासीत्। अन्ये यथा महिलाः सन्ति अन्य कर्मचारिणः आसन् तेषां भाषा भिन्ना आसीत्, पालीभाषा आसीत्। कथनस्य अभिप्रायः एवं भवति यद् प्रत्येकसमुदायस्य भाषा समानं न भवति। अतः अयं विकल्प एव किं भवति अत्र वास्तविकरूपेण शुद्धं भवति। भाषा संबंधी प्रतीक यादृच्छिक होती है। भाषा के संदर्भ में हर किसी का प्रतीक अलग अलग होता है। अतः सम्यक् विकल्प भवति ऑप्शन सी एव। परवर्ती प्रश्नं पश्यामः।
भाषा विज्ञान के अंतर्गत अध्ययन का क्षेत्र नहीं है। भाषा विज्ञान दृष्ट्या अध्ययनस्य क्षेत्रं नास्ति। अर्थपरिवर्तनं, ध्वनिपरिवर्तनं, काव्यध्वनिनिरूपणम् अथवा पदविज्ञानं वक्तुं शक्नुमः एव। भाषाविज्ञान अंतर्गत अध्ययन का क्षेत्र नहीं है। तेषु किम् अध्ययनस्य क्षेत्रं नास्ति एव। अर्थ, काव्य, पद, ध्वनि एवं प्रकार चत्वारविकल्पाः सन्ति एव। वदामः किं सम्यक् उत्तरं भवति। सम्यक् एव तृतीय विकल्प सी ऑप्शन एव शुद्धम् उत्तरं भवति। ये केपि पश्यन्ति किञ्चित् कमेंट बॉक्स मध्ये उत्तराणि लिखन्तु एव। भाषा विज्ञान अंतर्गत अध्ययन का क्षेत्र नहीं है इत्युक्ते अत्र भाषा विज्ञान दृष्ट्या विभाषा यः अन्तर्भुक्तं न भवति तद् भवति काव्यध्वनिनिरूपणम् इति। अतः सम्यक् विकल्प ऑप्शन सी भवति। अर्थपरिवर्तनम् आवश्यकमस्ति, ध्वनिपरिवर्तनं ज्ञातम् आवश्यकमस्ति, पदविज्ञानं ज्ञानम् आवश्यकमस्ति, किन्तु काव्यध्वनिनिरूपणम् इति एव अत्र मुख्यरूपेण न भवति एव। प्रश्नः अपि पश्यन्तु। अयं प्रश्नः आसीत् UGC 1994 मध्ये, 2001 मध्ये, 2001 मध्ये, भारद्वयं 2001 मध्ये आसीत्। इतोपि बहुवारम् उत्कले अपि अयं प्रश्नः आसीत् एव उत्कलीयपरीक्षासु। पश्यन्तु, भारतीय भाषाओं के मुख्य विभाग। द्वितीयम् अस्ति ध्वनि के आधार पर भारतीय भाषा के मुख्य विभाग, भारतीय भाषा के प्रकार। एतत् प्रश्नं त्रिविधम् अस्ति। भारतीय भाषाणां प्रकार अथवा भारतीय भाषाणां मुख्य विभाग एवं प्रकारेण प्रश्नाः भवन्ति एव। अत्र वदति विभागद्वयम् अथवा विभागत्रयम् अथवा विभागचतुष्टयम् अथवा विभागपञ्चकम् इति। पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति, विभागद्वयं भवति। भारतीयभाषाणां विभागद्वयं भवति। एकं किम् अस्ति, शतं वर्गः, अपरम् एकम् अस्ति केण्टं वर्गः। भारतीयभाषापरिवारस्य विभाजनम् एवं भवति। प्रारम्भिकभवसमये भवति किं, शतं वर्गः, अपरम् एकं भवति केण्टं वर्गः इति। शतं वर्गमध्ये भारतीयभाषा पुनश्च ईरानी भाषा आगच्छति। केण्टं वर्गमध्ये कैलस्टिक् भाषा, ग्रीक् शाखा अथवा इटालिक् शाखा, एताः शाखा आगच्छन्ति। अग्रे पुनश्च कैलटिक् शाखातः जर्मनी भाषा, इंग्रजी भाषा यः उत्पन्न भवति एव। तथैव शतं मध्ये भारतीय ईरानी भाषा आगच्छति। तत्र ईरानी शाखा मध्ये टिग्नाटिक् शाखा, प्राचीन फार्सी, आधुनिकभाषे एताः भवन्ति। भारतीय मध्ये आर्यभाषा, द्राविडभाषा एवं प्रकारेण तस्य विभाजनं भवति एव। अतः अग्रे कदाचित् तस्य चर्चां करोमि एव। एकवारं पुनश्च वदामि, भारतीयभाषाणां विभागद्वयं भवति। एकं भवति शतं वर्गः, अपरम् एकम् अस्ति केण्टं वर्गः। अत्र एतत् स्मरणे स्थापयन्तु। परवर्ती बिन्दुं पश्यामः। प्रश्न अस्ति, भारतीय भाषा में संस्कृत च वर्ग की उत्पन्न बताने वाला, भारतीय भाषा में संस्कृत की उत्पत्ति बताने वाला कौन है। UGC 25 मध्ये आसीत् एव प्रश्नः। कदाचित् अस्माकम् RST परीक्षा मध्ये एतादृशप्रश्नः न आगमिष्यति। ग्रीम्, वर्नर्, कालिक्स् अथवा ग्रास्मान्। वदामः अत्र सम्यक् विकल्पः किं भवति इति। एतस्य विषये कः वदति इत्युक्ते वर्नर् एव वदति भारतीयभाषा में संस्कृत की उत्पत्ति के विषय में। अग्रे अस्ति, भारतीय आर्यभाषा के कितने अवस्थाएं। आर्यभाषाणाम् अवस्था विषये अत्र प्रश्नं करोति। प्रश्नं पश्यन्तु, UGC 2001 मध्ये आसीत्, 2009 मध्ये अपि एवं प्रश्नः आसीत्। किं वदति, भारतीय आर्यभाषाणाम् अवस्था वदतु। भारतीय आर्यभाषायाः भागद्वयं भवति अथवा भागत्रयं भवति। पुनश्च वदति आर्यभाषा विषये वदति, तत् किञ्चित् स्मरणे स्थापयतु। भागचतुष्टयं भवति तो भागपञ्चकं भवति। पश्यामः चेत् भारतीयभाषा तु मुख्यरूपेण भारतीयभाषाणां मुख्यरूपेण विभागद्वयं भवति। एकमस्ति आर्यभाषा, अपरम् एकम् अस्ति द्राविडभाषा। किन्तु अत्र किं प्रश्नं करोति, आर्यभाषा मध्ये। अतः आर्यभाषा किं भवति, आर्यभाषाणां विभागत्रयं भवति। एकं भवति उत्तरीय, पूर्वीय, पश्चिमीय। इत्युक्ते उत्तरमध्ये हिन्दी, पूर्वमध्ये ओडिया, असामी, बंगाली, पुनश्च पश्चिममध्ये गुजराटी, मराठी, एताः भाषाः सन्ति। अतः सम्यक् विकल्पः अत्र किं भवति, विकल्प बी एव, त्रयः इति। सम्यक् विकल्पः भवति त्रयः एव। पुनरेकवारं वदामि, आर्यभाषाणां विभागत्रयं भवति। एकम् अस्ति उत्तरीय, पूर्वीय, पश्चिमीय। उत्तरे मध्ये हिन्दी, पूर्वमध्ये ओडिया, बंगाली, अहमिया, अन्ते अस्ति एव पश्चिमे मध्ये गुजराटी, पुनश्च मराठी एव। अग्रे पश्यामः। परवर्ती प्रश्न, संस्कृत भाषा आती है, क्षम्यतां, संस्कृत भाषा कस्य भाषा वर्गस्य एव अन्तर्भुक्ता भवति इति प्रश्नं करोति एव। द्राविड, यूरोपीय अथवा भारतीय अथवा अमेरिकीय। पश्यामः चेत् अत्र भारतीयभाषापरिवारस्य एव अन्तर्भुक्ता भवति एव संस्कृतभाषा एव।
यथा पश्यन्तु भारतीय पुनरेकवारं वदामि भारतीयभाषापरिवारस्य भागद्वयं भवति एकमस्ति शतम् अपरमेकमस्ति केण्टम् इति तत्र अनन्तरं पुनश्च भागं भवति शतं वर्गमध्ये किम् आगच्छति भारतीय इरानी शाखा भारतीयशाखामध्ये एव संस्कृतम् आगच्छति एव इरानी शाखामध्ये इरानी भाषा आगच्छति ट्यूनाटिक् भाषा प्राचीनभारतीय आधुनिकभाषा एता भाषा भवन्ति तद्वदेव केण्टम् वर्गमध्ये कैलेस्टिक् शाखा ग्रीक् शाखा द्राविड इटालिक् शाखा एवं प्रकारेण भाषा भवन्ति कैलेटिक् शाखा एव किं भवति अग्रे गत्वा तद् जर्मनी पुनश्च इङ्ग्राजी भाषा एतेषामेव उत्पत्तिः भवति अतः सम्यक् विकल्पः अस्ति संस्कृतभाषा भारोपीयभाषाणामेव किम् अन्तर्भुक्ते आगच्छति एव कौन सी भारोपीय परिवार की भाषा नहीं है एतासु का एक भारोपीय भाषा परिवार के अंतर्भुक्तः नास्ति अतः भाषा परिवारस्य भाषा नास्ति पश्यन्तु प्रश्नः UGC नेट् मध्ये 2024 मध्ये आसीत् BHU यत् भवति परीक्षा तत्र अपि प्रश्नः समानः आसीत् 2019 पुनश्च 2013 मध्ये एव किं भवति भारोपीय परिवारस्य भाषा नास्ति संस्कृतं तमिलः आङ्ग्ल पुनश्च अग्रे किं तमिल आङ्ग्लभाषा पुनश्च प्राकृतभाषा एवं प्रकार चतस्रभाषा उक्तवन्तः चत्वारः विकल्पाः संस्कृत तमिल आङ्ग्ल अथवा प्राकृत किम् अत्र सम्यक् विकल्पः भवति भवन्तः वक्तुम् अर्हन्ति एव भारोपीयभाषापरिवारे एतेषु कः अन्तर्भुक्तः नास्ति इति प्रश्नं करोति एव सम्यक् एव शीघ्रं वदामः एतासु एव का भाषा भारोपीयभाषापरिवारस्य अन्तर्भुक्ता नास्ति इत्युक्ते अत्र सम्यक् विकल्पः भवति किम् एव प्राकृतभाषा एतासु भाषासु अन्तर्भुक्ता न भवति किन्तु संस्कृत तमिल आङ्ग्ल एता भाषा भारोपीयभाषापरिवारस्य अन्तर्भुक्ता भवन्ति एव यथा पश्यन्तु आङ्ग्लभाषा भवति केण्टम् वर्गे आगच्छति केण्टम् वर्गस्य कैलेस्टिक् शाखा अनन्तरम् इङ्ग्राजी भाषा आगच्छति तद्वदेव तमिल् भाषा आगच्छति कुत्र इत्युक्ते भारतीयभाषापरिवारे आगच्छति किन्तु प्राकृतभाषा उदाहरणम् अत्र न लिखितं भवति प्राकृतभाषा भवन्तः अपभ्रंशभाषारूपेण स्वीकर्तुं शक्नुवन्ति परवर्ति प्रश्नं पश्यन्तु आङ्ग्लभाषा भारोपीयपरिवारस्य कया भाषया सम्बन्धः अस्ति आङ्ग्लभाषया अस्ति सा भाषा भारोपीयपरिवारस्य कया भाषया सह सम्बन्धः अस्ति इटालिक् कैलेस्टिक् ग्रीक् अथवा जर्मानिक् पूर्वं बहुवारं मया उक्तमेव भारतीयभाषापरिवारस्य विभागद्वयं शतं केण्टम् वर्गस्य भागत्रयम् एकमस्ति कैलेस्टिक् ग्रीक् इटालिक् अतः सम्यक् विकल्पः किं भवति अत्र कैलेस्टिक् शाखायाः अन्तर्भुक्ता भवति एव UGC मध्ये 2011 मध्ये प्रश्नः आसीत् एव आङ्ग्लभाषा भारोपीयपरिवारस्य कया भाषयाः सम्बन्धः भवति इत्युक्ते कैलेस्टिक् भाषया सहित सम्बन्धितः भवति एव इटालिक् भाषा नास्ति ग्रीक् भाषा अपि नास्ति यतोहि केण्टम् शाखाया एतद्वयमपि एक गणद्वयं भवति अपरम् एकम् आसीत् एव कैलेस्टिक् शाखाया अन्तर्भुक्तः भवति आङ्ग्लभाषा पुनश्च अपर एका भवति जर्मनी भाषा एव परवर्ती प्रश्नः अस्ति भारोपीयभाषापरिवारे शतं वर्गस्य कति प्रमुखभेदाः सन्ति शतं वर्गमध्ये शतं वर्गस्य भेदः कति अस्ति इति तत् प्रश्नं करोति एव 4 9 7 11 वदामः अत्र सम्यक् विकल्पः किं भवति भारोपीयभाषापरिवारः तु ज्ञातवन्तः तत्र शतम् एकम् अस्ति अपरं केण्टम् अस्ति केण्टम् वर्गे भागत्रयं भवति तत्र शतं वर्गे कति भागाः सन्ति इति तत्र प्रश्नं कुर्वन्ति 4 9 7 11 सम्यक् एव तत्र किमस्ति भारतीयशतं वर्गे वास्तविकरूपेण भारतीय इरानी शाखा इति एकं भवति तत्र अग्रे किं भवति चतस्रः भागः भवति यथा इरानी शाखा ट्यूनाटिक् शाखा प्राचीनफार्सी आधुनिकफार्सी एवं प्रकारेण भारोपीयभाषापरिवारे शतं वर्गस्य कति प्रमुखभेदाः इत्युक्ते 4 प्रमुखभेदाः ते च के इत्युक्ते इरानी ट्यूनाटिक् प्राचीनफार्सी आधुनिकफार्सी एवं प्रकारेण 4 सन्ति एव परवर्ती प्रश्नः अस्ति भारतीयभाषापरिवारे भारत इरानी कस्मिन् वर्गे अस्ति भारत पुनश्च इरानी एतयोः आगमनं कस्मिन् वर्गे भवति केण्टुम् वर्गे चीनी परिवारे शतं वर्गे अथवा अर्मानी परिवारे पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति शतं वर्गे एव आगच्छति शतं पुनश्च केण्टम् इति भवति केण्टम् वर्गे यूरोपियन् लाङ्ग्वेजेस् आगच्छति यूरोपियन् भाषा आगच्छति किन्तु शतं वर्गे भारतीयभाषा पुनश्च इरानी भाषा भवति अतः सम्यक् विकल्पः अत्र भवति शतं वर्गे इति एकवारं भवन्तः अत्र वदन्तु शतं कथम् आगच्छति अथवा कथम् इच्छति पुनश्च यदि सम्यक् अस्ति चेत् सम्यक् इति अनुभवन्ति इति पुनश्च एतत् सत्रमपि सर्वेषां कृते उपकारी भवति चेत् स्वकीयसमूहेषु अपि भवन्तः शेर् कुर्वन्तु यतोहि निःशुल्कं भवति भारोपीय परिवार की भाषा नहीं है भारतीय भाषाणां
भारतीयभाषापरिवारस्य भाषा नास्ति। UGC मध्ये आसीत् 2014 मध्ये एव। कैलस्टिक्, जर्मनिक्, इटालिक् अथवा CON नास्ति, अत्र संशयः एव। 21 प्रश्नस्य विकल्पः डी विकल्पः भवति, यतोहि बहुवारम् अस्माभिः चर्चां कृतमेव। भारतीयभाषामध्ये शतं केण्टं, शतं के सन्ति, शतं वर्गे केण्टं वर्गे के सन्ति, अतः सम्यक् विकल्पः अत्र ऑप्शन डी एव अस्ति। परवर्ती प्रश्नः अस्ति, का भारतीयभाषा अस्ति? एतासु भारतीयभाषा का अस्ति? ग्रीक भाषा, तेलुगु भाषा, कन्नड भाषा अथवा मलयालम भाषा? एतासु का एक भारतीयभाषा अस्ति? UGC मध्ये समानः प्रश्नः आसीत् 2014 तमे वर्षे। एतासु भारतीयभाषा अस्ति ग्रीक भाषा, तेलुगु भाषा, कन्नड भाषा अथवा मलयालम भाषा? वदामः अत्र सम्यक् विकल्पः किं भवति? भारतीयवर्गस्य एव भाषा इति पृच्छति एव। पश्यामः चेत् एते त्रयः वास्तविकरूपेण भारतीयभाषावर्गस्य अन्तर्भुक्ताः सन्ति द्राविडभाषामध्ये, किन्तु ग्रीक् भाषा किम् अस्ति? भारतीयभाषापरिवारस्य एकः अंशः अस्ति, अतः सम्यक् विकल्पः ग्रीक इति। परवर्ती प्रश्न अस्ति, निम्नलिखित में से कौन सा भारतीय परिवार की भाषा नहीं है? एतासु का एक भारतीय परिवारस्य भाषा नास्ति इति अत्र प्रश्नं करोति। मराठी, मलयालम अथवा गुजराती अथवा हिंदी? अरे तत्तु मराठी मलयालम गुजराती हिंदी, अत्र पश्यामः चेत् समानः अत्र प्रश्नः एव शुद्धम् अस्ति। यतोहि मराठी अस्माकं द्राविड मराठी मलयालम भाषाद्वयम् अस्माकं द्राविडभाषामध्ये अन्तर्भुक्तः। पश्चिमभाषामध्ये अस्माकं पश्चिममध्ये किम् अस्ति? गुजराती अस्ति, हिंदी मध्ये अस्ति, हिंदी अस्ति उत्तरभारते, अतः चत्वारः विकल्पाः एव तत् भारतीयभाषाणाम् एव अन्तर्भुक्ताः सन्ति एव। परवर्ती प्रश्नः पश्यन्तु, कवर्गस्य त्रयः प्रकाराः आसन्। प्राकृतः, पैशाची नाम प्रभेदः, मूलभारतीयध्वनिषु पहलवीयतां भाषायां पहलवीयभाषायां न एतेषु कुत्रापि। वदामः किञ्चित् प्रश्नः कष्टयुक्तम् अस्ति। कवर्गस्य त्रयः प्रकाराः आसन्, तदासन् मूलभारतीयध्वनिषु एव। परवर्ती प्रश्नः अस्ति, संस्कृतस्य भाषापरिवारः कथ्यते। संस्कृत कस्य भाषापरिवारस्य अन्तर्भुक्तः भवति? UPGDC मध्ये आसीत् 2014 मध्ये एव। भारतीयः, भारोपीयः, आर्यद्राविडः अथवा आर्यवर्तनीयः इति। 25 प्रश्नः अस्ति एव, संस्कृतभाषा कस्य परिवारस्य अन्तर्भुक्ता भवति? पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति? संस्कृतभाषा अस्माकं भारतीयभाषापरिवारस्य एव अन्तर्भुक्ता अस्ति एव। सम्यक् विकल्पः भारोपीयभाषापरिवारः इति। परवर्ती प्रश्नः अस्ति, भारतीयभाषा कस्मिन् भाषाखण्डे समाहितः? अफ्रीका, यूरोप, प्रशान्तमहासागरीय भाषाखण्डे अथवा अमेरिका भाषाखण्डे? वदामः अत्र सम्यक् विकल्पः किं भवति? भारतीयभाषा कस्मिन् भाषाखण्डे समाहिता इत्युक्ते एतद् हिमाचलप्रदेश स्टेट् मध्ये आसीत् 2015 तमे वर्षे एव। यूरेशिया, अस्माकं भाषा अपि यूरेशिया इत्युक्ते यूरोप् पुनश्च एशिया, एतयोः भाषाखण्डे एव एषा भाषा आसीत् एव। आफ्रिकाखण्डे न आसीत्, प्रशान्तमहासागरीयखण्डे न आसीत्, अमेरिकाखण्डे न आसीत्। सम्यक् विकल्पः भवति किं? यूरेशिया अर्थात् यूरोप् पुनश्च एशिया, एतयोः भाषाखण्डे एव भारतीयभाषा अथवा भारतीयभाषाखण्डः आगच्छति एव। परवर्ती प्रश्नः अस्ति, भारतीय प्रथमं केन उक्तं? JNU मध्ये परीक्षा, JNU यत् मेरिट् लिस्ट् आगच्छति संस्कृतार्थं, तत्र आसीत् प्रश्नः एव। भारतीय प्रथमम् इति शब्दं केन उक्तमेव? थोमास् रॉबर्ट्, विलियम्स् जोन्स् अथवा थॉमस् यंग अथवा मैक्स् मुलर्? भारोपीयम् इति शब्दः प्रारम्भिकसमये कः वदति इति प्रश्नं करोति एव। एतस् उक्तिः आसीत् थॉमस् यंग महोदयस्य एव। परवर्ती प्रश्नः अस्ति, भाषा की उत्पत्ति का मूल कारण? भाषा उत्पत्तेः मूल कारणं किम्? UGC नेट 2003 मध्ये आसीत् एव प्रश्नः। भाषा की उत्पत्ति का मूल कारण किं भवति? अर्थः, शब्दः अथवा ध्वनि? चत्वारः विकल्पाः सन्ति एव। भाषा उत्पत्तीनां मूलः किम् अस्ति इति? सम्यक् विकल्पः अस्ति ध्वनिः एव। ध्वनितः एव भाषायाः उत्पत्तिः भवति। ध्वनितः एव किं भवति? भाषा उत्पत्तिः भवति। यथा एकं शब्दं भवति, यदि किमपि अस्माकं द्रव्यम् अधः पतति, तदा किं शब्दम् आगच्छति? टिङ् टोङ् इति किमपि शब्दम् आगच्छति, तदपि एकं भाषा भवति, तद् किम् अपतति इति तेन ज्ञायते एव। अतः भाषा उत्पत्तेः मूलकारणं किं भवति? ध्वनिः इति एव शुद्धम् उत्तरं भवति एव। परवर्ती प्रश्नः अस्ति, भाषा की दैवी उत्पत्ति के सिद्धांत का समर्थन किसने किया? दैवी उत्पत्ति, भाषा दैवी उत्पत्ति इति सिद्धान्तस्य समर्थनं कः करोति? सुसमिल्स्, रूसो, अरस्तु अथवा हेण्डर्? वदामः अत्र सम्यक् विकल्पः किं भवति? सम्यक् एव दैव उत्पत्तिविषये तस्य कथनं भवति। सुसमिल्स् इति महोदयस्य वक्तव्यं भवति एव।
परवर्ती प्रश्न अस्ति भाषा के धातु सिद्धांत के प्रतिपादक है। धातु सिद्धान्तस्य प्रतिपादक एतेषु कः अस्ति? रुशो, हाराडर, मैक्समुलर अथवा अरस्तु? वदामः अत्र सम्यक् विकल्पः किं भवति? धातु सिद्धान्तस्य प्रतिपादकः एतेषु कः भवति इत्युक्ते धातु सिद्धान्तस्य प्रतिपादकः भवति मैक्समुलर महोदय। UPPGT मध्ये अयं प्रश्नः आसीत् एव पूर्वमेव। तो मित्राणि प्रायः वयं सम्प्रति 30 प्रश्नान् अत्र चर्चां कृतवन्तः संस्कृतभाषाविज्ञानसम्पर्के। अग्रे इतोपि सम्भवति चेत् सायङ्काले इतोपि एकं सत्रं, पुनश्च मध्याह्ने इतोपि एकं सत्रम् अथवा सायङ्काले एकं, रात्रौ एकम् एवं चर्चां कुर्मः, यत्र व्याकरण पुनश्च साहित्यसम्बन्धीयप्रश्नाः भविष्यन्ति। तावत्पर्यन्तं विरमामि मित्राणि। जयतु भारतं, वदतु संस्कृतं। पुनरेकवारं वदामि, वीडियो एकवारं शेर् कुर्वन्तु स्वमित्रैः सह। स्वकीयं भवन्तः कियत् अङ्कान् प्राप्तवन्तः तदपि लिखन्तु। विरमामि। जयतु भारतं, वदतु संस्कृतं। वन्दे मातरं। धन्यवाद। शुभरात्रि।